जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनास्त्याम शरदः शतं भूयच्च शरदः शतात् ॐ शं नो देवीरविष्ठय आपो भवन्तु पीतये शं योरभिस्रवन्तु नः ॐ यज्जाग्रतो दूरं दैति दैवं तदुसुप्तस्य तथैवैति दूरं गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु ॐ येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्तु विददेषु धीराः यत पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ॐ शिवसङ्कल्पमस्तु ॐ यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरं मृतं प्रजास् यस्मान्नृत किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु ॐ येनेदं भूतं भुवनं भविष्यत् परिगृहीतेन ममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु ఓం చెప్పులిప్పమ్మ బాబు బాబు చెప్పులిప్పమ్మ బాబు చెప్పులిప్పమ్మ అక్కడ హోమం చేస్తారు కదా బయట అక్కడ బయట ఇప్పండి దయచేసి ఓం ఓం యస్మిన్ రుచః సామయజు